तयोर्जगृहतुः पादान् राजा राज्ञी समागधी तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिननन्दतुः म्यूचुअल ग्रीटिंग अत्र उच्यते तावत् तयोः जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुः गुरुपत्नी च प्रीत्या प्रतिननन्दतुः जगृहतुः प्रतिननन्दतुः क्रियापदद्वयं जगृहतुः ग्रह धातोः लिट्लकारस्य प्रथमपुरुष द्विवचनान्तं प्रतिननन्दतुः इत्यपि लिट्लकारस्य प्रथमपुरुष द्विवचनान्तम् अत्र जगृहतुः इति क्रियापदस्य कर्ता कर्ता नाम अत्र कर्तारौ राजा मागधी राज्ञी च मागधी नाम मगधपुत्री मगधपुत्री मागधी राजा मागधी राज्ञी च तयोः अरुन्धती वसिष्ठयोः तयोः नाम अत्र अरुन्धती वसिष्ठयोः अग्रिमपङ्क्तौ गुरुर्गुरुपत्नी च इति वचनात् अत्र गुरुः गुरुपत्नी गुरोः गुरुपत्न्याः च इति वयम् ऊहितुं शक्नुमः तयोः नाम अरुन्धती वसिष्ठयोः पादान् जगृहतुः नमस्कृत्य पादान् जगृहतुः इत्यर्थः वसिष्ठमुनिः सः एव कुलगुरुः राजगुरुः कुलगुरुः च इति कृत्वा पादान् जगृहतुः परन्तु यदा वयं नमस्कारं कुर्मः अस्मच्छ्रेयान् वयं नमस्कारं कुर्मः पादस्पर्शः करणीयः इति नियमः अस्ति पादस्पर्शः न करणीयः विप्राणां पादस्पर्शः करणीयः किमित्युक्ते तेषां ते शिष्टाचारिणः भवन्ति तेषां मडिभङ्गः न स्यात् इति कृत्वा वयं बहिस्तात् आगच्छामः इति कृत्वा मार्गे किञ्चिदपि दोषः स्यात् इति धिया वयं विप्रस्य साष्टाङ्गनमस्कारं कुर्मः तस्य स्पर्शः न कर्तव्यः तस्य मडिभङ्गः मडि नाम तमिळ् मडि मडि शुचिरुचि शुचिः शुच्यर्थं तेषां शुच्यर्थं स्पर्शः न कर्तव्यः नो चेत् सः गत्वा पुनः स्नानं तेन करणीयं भवेत् इति तयोः पादान् जगृहतुः गुरुः गुरुपत्नी च प्रीत्या तौ तौ नाम द्वितीया द्विवचनान्तम् सः तौ ते तं तौ तान् इति भवति किल तं तौ इति तादृश तौ तौ नाम अत्र सुदक्षिणा दिलीपौ सुदक्षिण गुरुः गुरुपत्नी च प्रीत्या सुदक्षिणा दिलीपौ सुदक्षिणां दिलीपं च प्रतिननन्दतुः बहु स्पष्टमेव अर्थः स्पष्टः अत्र क्लेशो नास्ति सुगमः श्लोकः मागधी मगधराजपुत्री राज्ञी सुदक्षिणा राजा च तयोः अरुन्धती वसिष्ठयोः पादाञ्जघ्रतुः पादः पादः पद इत्यपि अङ्घ्रिः चरणः अस्त्रियां नाम द्वैलिङ्ग्यम् इत्यमरः पादग्रहणम् अभिवादनं गुरुपत्नी गुरुश्च कर्तारौ सा च स च तौ सुदक्षिणा दिलीपौ कर्मभूतौ प्रीत्या हर्षेण प्रतिनन्दतुः आशीर्वादादिभिः संभावयान् चक्रतुः इत्यर्थः संभावयान् चक्रतुः कौ अरुन्धती वसिष्ठौ इत्यर्थः
आशीर्वादादिभिः इत्युक्ते आशीर्वादकरणे अरुन्धती वसिष्ठावेव अर्हतः इत्यस्माभिः अवधेयम्। अस्तु, एतस्य सरलसंस्कृतेन सुदक्षिणा दिलीपश्च गुरुं वसिष्ठं गुरुपत्नीम् अरुन्धतीं च नमश्चक्रतुः। ततः सपत्नीकः गुरुरपि ताभ्याम् आशीषं ददौ। तयोर्जगृहतुः पादौ राजा राज्ञी च मागधी तौ गुरुपत्नी च प्रीत्या प्रतिननन्दतुः। सुदक्षिणा दिलीपौ उभौ अरुन्धती वसिष्ठयोः चरणौ भवन्दाते भवन्दे भवन्दाते भवन्दीरे इति तस्य रूपाणि लिट्लकारस्य वदि धातुः आत्मनेपदी धातुः। अरुन्धती वसिष्ठौ च उभौ सुदक्षिणा दिलीपौ स्नेहेन आशिषा अनुजगृहतु। अनुग्रहं कृतवन्तौ इत्यर्थः। एकवारं श्लोकं पठामः। तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिननन्दतुः।